हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 11. दिनम्। अग्रिमश्लोकतः 31तमश्लोकपर्यन्तम् एकः गणः तत्र वस्तुतः 30तमश्लोकपर्यन्तं वा 31श्लोकपर्यन्तं वा तत्र एकः गणः भवति। तत्र वस्तुतः तान् सर्वान् दृष्ट्वा सः कीदृशः भवति अथवा कीदृशं तस्य मनसि कीदृशं चिन्तनं भवति, तेन तत् सः कथं व्यक्तीकरोति, एतत् सर्वम् अत्र उच्यते। अस्तु, प्रथमं वयं श्लोकं पठामः। ततः पूर्वं कश्चन विषयः तत्र चिन्तनीयः अस्ति। अत्र वस्तुतः इतः एव अस्मात् श्लोकादारभ्य एव तत्र विषयः कश्चन भवति। उदाहरणम् अत्र कृपा इति शब्दः भवति, पुनः विषीदन् इति शब्दः भवति। तथा तत्र मुख्यशब्दाः तत्र भवन्ति इति कारणेन प्रथमं तेषां किञ्चित् परिचयं वयं प्राप्नुमः, ततः परं श्लोकपठनं वयम् आरभामहे। अत्र प्रथमम् आदौ अस्माभिः एतत् अवगन्तव्यं, तत्र कृपा नाम का, तथा विषादः नाम कः। एवम् एतद् यदि अस्माभिः अवगम्यते तदानीम् येषां श्लोकानाम् अवगमनमपि सरलं भवति। तत्र विचारः इति वदामश्चेत् वस्तुतः अस्माभिः पूर्वं दृष्टं संसारः इत्यस्मिन् विषये तत्र क्रोधादयः संसारः भवति इति वयं दृष्टवन्तः। तत् कथम् उत्पद्यते इत्येतद् वयम् अत्र पश्यामः। अत्र कामः भवतु, क्रोधः भवतु, द्वेषः, रागः, एतत् सर्वमपि कथम् उत्पद्यते इति चेत् कदापि कस्यापि न कोऽपि भावः विद्यते यावत्पर्यन्तं तस्य सङ्गः भवति। यावत्पर्यन्तं तस्य जनस्य वा पुरुषस्य सङ्गः यस्मिन् कस्मिन्नपि विषये न भवति, तावत्पर्यन्तं तस्य संसारः नैव भवति। इत्युक्ते तस्य कोपः, क्रोधः, लोभः, मोहः न कोऽपि भवति। आदौ यदि तस्य सङ्गः कस्मिंश्चित् विषये भवति, तदानीं ततः परम् एवम् एते भावाः उत्पद्यन्ते इति ज्ञातव्यम्। अतः सङ्गः इति आदौ अस्माभिः अवगन्तव्यम्। सङ्गः नाम वस्तुतः विषयस्पर्शः अथवा विषयेषु अस्माकं चिन्तनकरणमेव अत्र सङ्गः इति उच्यते। वस्तुतः यस्य कस्यापि चिन्तनम् अस्मासु भवति चेत् तर्हि तत्र तस्मिन् विषये सङ्गः अस्ति इति ज्ञातव्यम्। अयं सङ्गः अग्रे पुनः लौकिक व्यावहारिकरूपः अपि सङ्गः भवितुमर्हति, अथवा मानसिकः अपि सङ्गः भवितुमर्हति। मानसिकः सङ्गः नाम यत्किमपि वयं चिन्तनं कुर्मः, चिन्तनकरणेन चिन्तनविषये अस्माकं सङ्गः भवति। तेन पुनः लौकिकव्यावहारिकरूपः अपि सङ्गः भवति। कथं? तेन चिन्तनेन वयम् अस्मिन् लोके व्यवहरामः, तत्र पुनः अन्येषु विषयेषु अन्यासु व्यक्तिषु च अत्र सङ्गः भवति इति ज्ञेयम्। अत्र सङ्गः इस् थिङ्किङ्ग् अबौट् सम्थिङ्ग् आर् गेटिङ्ग् इन् कनेक्षन् वित् सम्थिङ्ग्। सो तथा सङ्गः इति उच्यते। सो यदा सङ्गः भवति, इदानीं कस्याश्चित् व्यक्तेः चिन्तनम् अस्मासु भवति इति चिन्तयन्तु। तदानीं तत्र पुनः द्विधा तस्य तदानीं भावः भवितुम् अर्हति अस्मासु। एकः भावः द्वेषः भवितुमर्हति अथवा रागः भवितुमर्हति। यत्किमपि वयं चिन्तनं कुर्मः, तेन चिन्तनेन द्वेषः वा भवति अथवा रागः वा भवति। अत्र द्वेषः नाम हेट्रेड्नेस् आन् दट् पर्टिक्युलर् सब्जेक्ट् आर् विषय, and ragaha is an attachment to that subject or vishaya. So sangaha is just a connection. It doesn't say dvesha or raga. Sangha is just a simple connection, thinking about that particular subject or object. But when you continuously think or when you have continuous sangha, then it can generate a dvesha or a raga. A dvesha is अनिष्टं किमपि वयं चिन्तयामः तदानीं द्वेषः भवति। यदि इष्टं किमपि वयं चिन्तयामः तदानीं रागः भवति। अथवा तेन चिन्तनेन यदि सुखं भवति तदानीं रागः, तेन चिन्तनेन यदि दुःखं भवति तदानीं द्वेषः भवति।
एतत् अवगम्यते इति मन्ये. So द्वेषः is just a simple hatredness and raga is some attachment. अत्र रागशब्देन अत्र पर्यायशब्दाः अपि भवन्ति. रागः, कामः, प्रीतिः, स्नेहः एवं एते शब्दाः सर्वे अपि रागशब्देन भवन्ति. परन्तु तत्रापि सूक्ष्मभेदाः भवन्ति. परन्तु एते शब्दाः अथवा एते सर्वे भावाः अपि एकत्र भवन्ति. द्वेषः पुनः शत्रुत्वं तथा एवं तादृश विपरीतभावाः अपि एकत्र भवन्ति. एवं द्विधा तत्र भावाः भवितुम् अर्हन्ति यदि सङ्गः जायते. इदानीं द्वेषविषये वयं किमपि चिन्तनं न कुर्मः. अस्मिन् प्रसङ्गे नास्ति इति कारणेन द्वेषविषये न किमपि चिन्तनं क्रियते अधुना. अत्र रागः एव अत्र विषयः भवति, भगवद्गीतायाः विषयः. अत्र रागः इत्यनेन प्रीतिः अथवा स्नेहः इति वक्तुं शक्नुमः. कस्मिंश्चित् विषये अस्माकं प्रीतिः भवति अथवा स्नेहः, कामः किमपि भवति इति चिन्तयन्तु. तदानीं ततः परं पुनः केचन अन्ये मनोभावाः भवितुम् अर्हन्ति. सो ते के इति वयं क्रमशः पठामः. अधुना किमपि इष्टतमम् अथवा प्रीतिमत् वस्तु किमपि अस्ति इति चिन्तयन्तु. मधुरम् अस्ति इति चिन्तयन्तु. अहं मधुरं बहु इच्छामि, अतः मधुरम् अस्ति इत्येव चिन्तनं कुर्मः. यदि मधुरं वयं साक्षात् प्राप्नुमः तदानीं तृप्तिः भवति, आनन्दः भवति, सन्तोषः भवति, हर्षः भवति, तत्सर्वं भवति. यदि मधुरम् अस्ति, अहं मधुरम् इच्छामि, मधुरम् अस्ति, परन्तु मधुरप्राप्तौ तत्र मध्ये विघ्नः अस्ति कश्चन इति चिन्तयन्तु. अत्र विघ्नः मधुरप्राप्तिं बाधते अयं विघ्नः. So there is something which obstructs you to reach the madhuram. To gain the madhuram, there is some obstruction in the middle. So tadanim kim bhavati itukte यदि सः विघ्नः अथवा तद् बाधकं यदस्ति तस्य बलवत्वम् अधिकं नास्ति, तस्य जयं वयं कर्तुं शक्नुमः, तदानीं तत्र कोपः वा क्रोधः वा भवति. किमपि मधुरमस्ति, मधुरं प्राप्तुं तत्र विघ्नः कश्चन भवति अथवा बाधकं किमपि भवति प्राप्तौ, तदानीं तद् बाधकम् अस्माभिः जेतुं शक्यं वर्तते इति यदि चिन्तनं कुर्मः, तदानीं क्रोधः भवति. क्रोधेन तस्य जयः भवति, मधुरं वयं प्राप्नुमः. अतः क्रोधः, कोपः एवं एते भावाः तत्र भवन्ति. मधुररक्षणार्थं मधुरप्राप्तौ पुनः बाधकं भवति, तद् बाधकं बलीयः अस्ति इति चिन्तनं कुर्मः. बलीयः नाम वेरि बलवत् अस्ति, अतः तद् मधुरं रक्षितमस्ति, तेन अहं मधुरं प्राप्तुमेव न शक्नोमि, अहं समीपं गच्छामि चेत् तद् मां बाधते इति चिन्तनं कुर्मः. तदानीं तत्र भयं भवति. इदानीं किमपि वस्तु अस्ति, तस्य रक्षकः कश्चन अस्ति, रक्षकः दुर्बलः अस्ति इति चिन्तनं कुर्मः. तदानीं वयं क्रोधेन तं रक्षकं जित्वा तद्वस्तुं वयं प्राप्तुं शक्नुमः. यदि स एव रक्षकः यदि बलवान् अस्ति तर्हि तदानीं तत्र भयं भवति. तदानीं क्रोधः न भवति, तत्र भयं भवति. अत्र अयं रक्षकः बहु बलवान् अस्ति, अहं जेतुं न शक्नोमि, अहं किं करोमि इति भयं तत्र भवति. स भयमपि कश्चन भावः रागेण भवति. इदानीं तत्र एतादृश बन्धः न कोऽपि अस्ति चिन्तयन्तु. अत्र रक्षकः वा किमपि नास्ति, साक्षात् वयं मधुरं प्राप्तुं शक्नुमः. मम समीपे मधुरम् अस्ति अथवा तद् प्रियतमं वस्तु मम समीपे एव अस्ति इति चिन्तयन्तु. इदानीं तादृश वस्तुनः नाशः भवति इति चिन्तनं कुर्मः. यदि तादृश वस्तुनः नाशनं भवति इति यदि चिन्तनं कुर्मः, यदि नाशनं भवति इति यदि ज्ञायते, तदानीम् अस्मासु शोकः भवति. इत्युक्ते नाशः नाम साक्षात् तद् वस्तुनः नाशः वा अथवा तद् वस्तुनः दूरदेशगमनात् तस्मिन् विद्यमानस्य सङ्गस्य नाशः वा भवति चेत् तदानीं शोकः भवति. इत्युक्ते तत्र वस्तुतः रागः अस्ति, तद्वस्तु मम समीपे अस्ति, तस्य प्रीतिम् अहम् अनुभवामि, परन्तु तस्य नाशः भवति इति यदि वयं चिन्तनं कुर्मः, तदानीं
यः भावः भवति सः शोकः इति उच्यते। अत्र नाशः नाम नाशः अभवत् अथवा भवति अथवा भविष्यति, यत्किमपि भवतु। मम किञ्चित् प्रियतमं वस्तु आसीत्, तस्य नाशः जातः, अतः मम शोकः, अथवा तस्य नाशः जायमानः वर्तते अतः मम शोकः, अथवा तस्य नाशः भविष्यति अग्रे, श्वः तद्वस्तु न भविष्यति मम समीपे, तदानीं शोकः भवति। अतः रागः यदा भवति तेन रागेण एते भावाः अथवा एतादृशभावाः उत्पद्यन्ते इति ज्ञेयम्। अतः क्रोधः कदा भवति? वस्तुनः प्राप्त्यर्थं तत्र यदि विघ्नः भवति, विघ्नस्य बलीयस्तुवे तत्र क्रोधः, विघ्नस्य बलीयस्तुवे भयं, पुनः तादृशप्रियतमवस्तुनः नाशे शोकः इति भावाः भवन्ति। इदानीं यदि एते भावाः कुत्र भवन्ति इति, अस्माकं मनस्सु एव एते भावाः भवन्ति। क्रोधः अपि मनसि एव भवति, भयमपि मनसि एव भवति, शोकः अपि मनसि एव भवति। अत्र क्रमः अवगम्यते इति मन्ये। प्रथमं न कोऽपि भावः कस्यचित् विद्यते इति ज्ञेयम्। सर्वे अपि भावाः तत्र सङ्गेन एव भवन्ति। पुनः सङ्गेन तत्र द्विधाः भावाः भवन्ति, द्वेषात्मकाः भावाः अथवा रागात्मकाः भावाः भवन्ति। यदि रागः भवति, पुनः रागेण तत्र पुनः आनन्दः, सन्तोषः, हर्षः एवं साक्षात् प्राप्तौ एते भावाः भवन्ति। तत्र प्राप्तिविघ्ने तत्र क्रोधः वा भयं वा भवति, पुनः तस्य नाशे शोकः भवति। अयं क्रमः तत्र विद्यते इति ज्ञेयम्। पुनः एते भावाः अस्माकं मनस्सु एव भवन्ति इत्यपि ज्ञेयम्। इदानीम् अग्रिमः कश्चन विषयः अपि भवति। अत्र अन्तःकरणम् इति वयं जानीमः। वस्तुतः अन्तःकरणशब्दः मनसः पर्यायवाचकशब्दः भवति वस्तुतः अन्तःकरणम् इत्येतत्। परन्तु कदाचित् तत्र अन्तः तत्र विभागः अपि दृश्यते। अन्तःकरणे अपि मनः भवति, बुद्धिः भवति इति स्वीकुर्मः। परन्तु अन्ये विषयाः अपि भवन्ति। अधुना अस्मिन् प्रसङ्गे इमौ द्वौ भागौ तत्र भवतः इति वयं जानीमः। अन्तःकरणमस्ति, अन्तःकरणे मनः भवति, बुद्धिः अपि भवति। सर्वदा इन्द्रियविषयानुगुणं तत्र चिन्तनानि भवन्ति मनसि। बुद्धौ तु विवेकानुगुणं तत्र चिन्तनं भवति। अत्र बुद्धिः नाम तत्र विवेकः अवश्यं भवति। अयम् उत्तमः विषयः, अयं धर्मः, अयम् अधर्मः, अयम् उत्तमः विषयः, अयम् अनुत्तमः विषयः, एवं विवेकशीला भवति बुद्धिः। इमौ द्वौ अपि भागौ तत्र अन्तःकरणे भवति इति ज्ञातव्यम्। अत्र एते भावाः, क्रोधः वा भयं वा शोकः वा, एते भावाः सर्वे अपि मनसः भावाः भवन्ति। अत्र वस्तुतः क्रोधः वा भयं वा शोकः वा, एते वस्तुतः मनसः रोगाः भवन्ति इत्यपि केचन वदन्ति। मनः अस्ति, अत्र आरोग्यवत् मनः कदा भवति? एते भावाः यदा न भवन्ति तदानीं सः मनः आरोग्यवत् अस्ति इति उच्यते। यदि एते भावाः भवन्ति, यदि क्रोधः भवति, यदि भयं भवति, यदि शोकः भवति, तदानीं तद् मनः तस्य मनसः आरोग्यं नास्ति इति उच्यते। अतः एते सर्वे अपि यद्यपि मनसः भावाः सन्ति, वस्तुतः मनसः रोगाः एते भवन्ति। इदानीं यदि मनसः रोगः भवति, मनसः रोगस्य बलीयस्त्वे तत्र बुद्धेः अपि रोगः भवति। So when your mind is affected, your intelligence is also affected. So बुद्धेः अपि रोगः भवति। तत्र यदि क्रोधः भवति, भयं भवति, शोकः भवति इति चिन्तयन्तु। अस्माकं बुद्धिः सम्यक् कार्यं न करोति वस्तुतः। यदि क्रोधः भवति तदानीं वयम् अस्माकं विवेकशक्तिः हीना भवति। विवेकज्ञानमेव न भवति क्रोधः यदा भवति, यदा भयं भवति, यदा शोकः भवति। तदानीं यदा बुद्धेः स्वशक्तिः हीना भवति, नष्टा भवति अथवा हीयमाना भवति,
तर्हि तत्र बुद्धेः रोगः अस्ति इत्येव उच्यते। तादृश भावः अथवा तादृश बुद्धेः रोगः एव मोहः इति उच्यते। अत्र मोहः नाम बुद्धेः विवेकशक्तिहीनता एव मोहः इति उच्यते। So the buddhi loses its power of discrimination. So that is called as moha. So why this happens? Because of these other bhavas like krodha or bhayam or shoka or all of these things. So these things causes the buddhi moha. So यदि मोहः भवति तदानीं साक्षात् अस्माकं चिन्तनशक्तिः इत्युक्ते स्मृत्याधारितचिन्तनशक्तिः नष्टा भवति। चिन्तनं भवति परन्तु विवेकेन चिन्तनं न भवति। अत्र चिन्तनं कथं भवति? इदानीं शोकः भवति, भयं भवति, क्रोधः भवति चेत् तत् समर्थयितुं बुद्धिः कार्यं करोति। सः रक्षकः बहु बलवान् अस्ति इति भयं भवति इति चिन्तयन्तु। तदानीं बुद्धिः कीदृशकार्यं करोति? आम्, सः बलवान् अस्ति, सः तादृशः अस्ति, एवं तत्र समर्थनं कर्तुं बुद्धिः कार्यं करोति। परन्तु तत्र विवेकः कथं करणीयः इत्यत्र बुद्धेः प्रसक्तिः न भवति। अयमेव मोहः इति उच्यते। अयमेव क्रमः वस्तुतः। सङ्गः तथा द्वेषः वा रागः वा भवति, तथा क्रोधः भयं शोकादयः भवन्ति, तथा बुद्धेः मोहः भवति इति क्रमः। अयं क्रमः द्वितीय अध्याये अस्ति वस्तुतः। अत्र ध्यायतो विषयान् पुंसः सङ्गस्तेषु उपजायते। अत्र यः पुरुषः कस्यचित् विषयस्य ध्यानं करोति, तन्नाम कस्यचित् विषयस्य चिन्तनं करोति, तस्य पुरुषस्य सङ्गः तेषु विषयेषु उपजायते। तदेव, यदि चिन्तनं भवति तस्मिन् विषये तस्य सङ्गः भवति। यदि सङ्गः भवति, सङ्गात् जायते कामः। कामः अत्र रागः इति शब्दः मया प्रयुक्तः। अत्र कामः, रागः, प्रीतिः, स्नेहः तत्सर्वं तत्र सङ्गात् जायते। पुनः तादृशात् कामात् क्रोधो अभिजायते। अस्माभिः सर्वं दृष्टं, क्रोधः भयं शोकः, परन्तु तत्र श्लोके क्रोधः भवति इति उक्तं। क्रोधः अभिजायते। पुनः क्रोधात् भवति सम्मोहः। यदि क्रोधः भवति तर्हि बुद्धेः मोहः भवति, इत्युक्ते चिन्तनशक्तिः नष्टा भवति। सम्मोहात् स्मृतिविभ्रमः। यदि सम्मोहः भवति तदानीं स्मृतेः भ्रमः भवति। स्मृतिः नाम तत्र शिष्टाचारः अथवा धर्माधर्म विवेकशक्तिः, अथवा पुनः स्मृतिः इत्युक्ते आचार्याणाम् उपदेशः वा, अथवा स्मृतीनाम् उपदेशः वा, अथवा श्रुतीनाम् उपदेशः वा, तत्सर्वं तत्र न तिष्ठति, तस्य भ्रमः भवति। यतः अस्माकं विवेकः तथैव भवति, एतत् सत्यम्, एतत् असत्यम्, एतत् करणीयम्, एतत् न करणीयम् इति एतद् वयं कथं अस्माकं बुद्धिः निर्णयति? एतादृशज्ञानेनैव, कस्यचित् उपदेशेन वा, पुनः कस्यचित् पठनेन वा, एतत् उत्तमकार्यं तत् करणीयम्, एतत् अनुत्तमकार्यं तत् न करणीयम्, एतत् चिन्तनं स्मृतिना एव भवति। इदानीं तादृश स्मृतेः विभ्रमः भवति, तस्य स्मृतिः नष्टा भवति। स्मृति you can take it as a memory, or you can take it as a upadesha or anything of that category. Basically, foundation based on which the actual decision is taken, that foundation is lost. So यदि स्मृति भ्रंशात् बुद्धिनाशः भवति, बुद्धिः कार्यं न करोति। यदि बुद्धिः न कार्यं करोति इत्युक्ते वस्तुतः मनुष्याणां विशेषता का अस्ति? अस्माकं विवेकशक्तिः एव अस्माकं विशेषता भवति। यदि बुद्धिनाशः भवति तर्हि सः जनः प्रणश्यति। यदि सः जीवन् अस्ति तथापि सः मृतः एव मन्यते इति अनयोः श्लोकयोः भावः। This actually covers the entire process. That's what I covered in the overall in a shorter way. अतः अयं क्रमः स्मर्तव्यः भवति। अत्र पूर्वत्र अर्जुनेन किम् उक्तम् अथवा किं कृतम् चेत्,
सः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते सेनयोः उभयोः मध्ये रथं स्थापय इति वदति सः। कथं वदति तदानीं धनुरुद्यम्य युद्धार्थं सिद्धः भूत्वा तदानीं पुनः ऋषिकेशं प्रति इदं वाक्यम् उक्तवान् सः अर्जुनः। तदानीम् एते भावाः नासन् अर्जुने। यदि सः सर्वान् तत्र उपस्थितान् सर्वान् अपश्यत्, तत्र इदानीं पश्यन्तु, पूर्वं किम् उक्तवान्? कैः मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे, पुनः धार्तराष्ट्रस्य दुर्बुद्धेः प्रियचिकीर्षवः अत्र योत्स्यमानान् अवेक्ष्य अहम्. So everywhere he says, I want to see the other person who wants to fight and who is in the side of Dhartarashtra, the bad Dhartarashtra. I want to see all of them. But what he saw actually in the middle, actually before he go to the middle of the Sena, he wanted to see these things. कैर्मया सह योद्धव्यमस्ति, धार्तराष्ट्रस्य दुर्बुद्धेः प्रियचिकीर्षोन् अथवा योत्स्यमानान् एतान् द्रष्टुं सः इष्टवान्. परन्तु सः किं दृष्टवान्? वस्तुतः पितॄन् दृष्टवान्, पितामहान् दृष्टवान्, आचार्यान् दृष्टवान्, मातुलान्, भ्रातॄन्, पुत्रान्, पौत्रान्, सखीन्, स्वशुरान्, सुहृदः, एवम् एतान् दृष्टवान्. परन्तु योत्स्यमानान् वा धार्तराष्ट्रस्य प्रियचिकीर्षुन् वा अथवा यैः सह तेन योद्धव्यं वा तान् सः न दृष्टवान्. अतः किं ज्ञायते? अत्र तस्य रागः जातः इति ज्ञायते. So these two shlokas shows that the raga has come out from Arjuna. So he is seeing all these people as relatives. So tatha atra avgantavyam. Tatah param kim bhavati agre कृपया परयाविष्टः. अत्र कृपाश् इति शब्दः रागशब्दार्थे भवति. अत्र कृपा इत्यनेन दया इति अर्थः, करुणा इति अर्थः. परन्तु दया वा करुणा वा कदा भवति? यत्र अस्माकं रागः भवति, यत्र अस्माकं प्रीतिः भवति, तदानीं कृपा वा भवति. अतः वस्तुतः अत्र रागशब्दार्थे एव कृपा इति मन्तव्यम्. अत्र कृपा इत्यनेन रागः, पुनः विषादः इत्यनेन तत्र शोकः उच्यते इति ज्ञातव्यम्. इदानीम् अत्र किं भवति? एतेषु श्लोकेषु तेन रागेण तत्र शोकः भवति इति अत्र उच्यते. So first two shlokas he saw all the bandhavas and he expressed his raga, and in the next few shlokas he is going to express the shoka. That is this stage, next stage. And in the 31st shloka, na shreyo anupashyami hatva swajanamahave. From there again the na kangshe vijayam krishna na cha rajyam sukhani cha. From there the last stage of the moha starts to evolve. So the moha starts to evolve from the 31st or 32nd onwards. That's the krama, it is shown here. So in the second set, what we are going to see is he gets the shoka because of the raga, and because of the shoka, how he feels is expressed here. So इदानीम् अत्र प्रश्नः भवति, किमर्थं सः शोकम् अनुभवति? शोकः कदा भवति? प्रियस्य वस्तुनः नाशः यदा भवति तदानीं शोकः भवति. अत्र प्रियवस्तु प्रियं किम् अस्ति अत्र अर्जुनस्य इति चेत्, अत्र एते सर्वे अपि अर्जुनस्य प्रियाः भवन्ति. अत्र पितरः वा, पितामहः वा, आचार्याः वा, मातुलाः वा, तत्र सर्वत्र अपि अर्जुनस्य प्रीतिः अस्ति. इदानीं तेषां नाशः अवश्यं भवति. अत्र कस्य जयः भवति, कस्यचित् जयः भवति चेत् अपरस्य अवश्यं जयः न भवति, तत्र अपरस्य नाशः भवति. इदानीम् अपरस्य नाशः भवति चेत् तत्र सः अपरः प्रियः अस्ति, तदानीं तत्र शोकः भवति अर्जुने. अतः तत्र शोकः किं भवति? अत्र अग्रे नाशः भविष्यति इति चिन्तयित्वा अर्जुनस्य शोकः अत्र भवति. तदा चिन्तनेन एव तादृश शोकेन एव तत्र अर्जुनः कीदृशम् अनुभवति इति अग्रिमश्लोकचतुष्टयं वर्तते. Yeah, that is all for today. Thank you all for watching this video online. If you have any queries or if you have anything to share, you can post them in the comment section below. If you like to join the live sessions, you can use the link given in the description to register for the course. Make sure that you meet the prerequisites of this course.
And if you like this video, please like and share this video with the others. And let us meet in the next session. Dhanyavadaha.